सफला एकादशी कीर्तनम् सफला एकादशीं भजामि श्रीविष्णुं सर्वसिद्धिप्रदां धर्मार्थकाममोक्षदात्रीं भक्तवत्सलं शरणं व्रजामि पापनाशिनीं पुण्यदात्रीम् अच्युतं शाश्वतं विभुं सर्वविघ्नविनाशिनीं सफलां शुभदायिनीं पौषकृष्णपक्षसमये एकादशीं शुभं स्मरामि लक्ष्मीपतिं जगत्त्रातारं सफलां शुभप्रदां यज्ञानां सहस्रफलम् एकादश्यां लभ्यते ध्रुवं विष्णुसेवां यः करोति सफलं तस्य जीवनं भक्तविघ्नविनाशिनीं सर्वसिद्धिप्रदां विभुं सफलां शरणं यामि श्रीविष्णुं शाश्वतं भजे सफला एकादशीं भजामि श्रीविष्णुं सर्वसिद्धिप्रदां धर्मार्थकाममोक्षदात्रीं भक्तवत्सलं शरणं व्रजामि सर्वपापविनाशनं सर्वशुभप्रदां विभुं सफलां पुण्यदायिनीं नारायणं नमाम्यहं सर्वलोकप्रकाशिनीं सर्वदुःखनिवारिणीं सर्वमङ्गलदायिनीं सफलां विष्णुप्रियां भजे सर्वयज्ञफलप्रदां सर्वविघ्नविनाशिनी सर्वसिद्धिप्रदां नित्यं सफलां विष्णुप्रियां भजे सफला एकादशीं भजामि श्रीविष्णुं सर्वसिद्धिप्रदां धर्मार्थकाममोक्षदात्रीं भक्तवत्सलं शरणं व्रजामि सर्वपापविनाशिनीं सर्वशुभप्रदां विभुं सर्वसिद्धिप्रदां नित्यं सफलां विष्णुप्रियां भजे सर्वलोकप्रकाशिनीं सर्वदुःखनिवारिणीं सर्वमङ्गलदायिनीं सफलां विष्णुप्रियां भजे सफला एकादशीं यः पठेत् सर्वसफलं लभेत् ध्रुवम्।